नमो भगवते वासुदेवाय धन्वन्त्रये अमृतकलशहस्ताय सर्वामय प्राचीने अस्मिन् विश्वद्वितीय वर्ल्ड आयुर्वेद समिट इदानीम् आरभ्यते। भवतः सर्वान् अस्माकं हार्दिक स्वागत कुर्मः। अधुना अस्माकम् आदरणीय अतिथयः आगच्छन्ति तेषां स्वागतार्थपुष्पे समर्पयामि। कृपया आसनम् अधिरोहतु। अहं स्नेहल प्राचीन आयुर्वेद विषये भाषणं दातुम् आह्वयामि। आयुर्वेदं महान विज्ञान परंपरा आसीत्। अस्य उद्गम वेदेषु दृश्यते, विशेषतः अथर्ववेदे। आयुर्वेदस्य मुख्य लक्षणं स्वस्थस्य स्वास्थ्यरक्षणम्, आयुर्वेदस्य विकारप्रशमनम् इति। चरक सुश्रुत महान ऋषे अस्य चरकसंहिता चिकित्साया प्रख्यातं, सुश्रुतसंहिता शल्यक्रियाया विश्वविख्यातम् आसीत्। धन्यवादः। अधुना अहम् आदरणीय मुख्य अतिथि आयुर्वेदस्य महत्त्वम् उपरि भाषणं दातुम्। आयुर्वेद केवलं चिकित्साशास्त्रं न अपितु जीवनस्य तत्त्वज्ञानम् अस्ति। एष वदति जीवनं प्रकृतिसह सङ्गति इति। यदा मन शरीरम् इन्द्रियाणि च सम्यक् सन्तुलनानि भवन्ति तदा एव आरोग्यं सम्पद्यते। आयुर्वेद स्वास्थ्य न केवलं रोगभाव किन्तु संतोष शांति एव आत्मसंबोध आहे। सर्व जगत पंचमहाभूते निर्मितम् इति सिद्धान्ते आयुर्वेद मानवं ब्रह्माण्डस्य अंश इति समस्यते। धन्यवादः। अधुना अहं शिवराजं तनिष्कं च आयुर्वेदविषये काव्यप्रस्तुति कर्तुं विनयान्वितम् आह्वयामि। आयुर्वेदो महान शास्त्रं ऋषिभिः उपदर्शितं। मानवस्य हितार्थस्य वेदेषु निखिललिखितम्। अथर्ववेद अद्भुत स्वास्थ्यस्य परं धमम्। रोगाणां नाशकारणस्य जीवनस्य सुगमपथम्। वातापित्तं कफश्चैव दोषशास्त्रप्रधानकः। एतेषां सन्तुलनस्य स्वस्थस्य मूलकारणम्। खाद्यं पानं सुख निद्रा एते सर्वे समुचिना। यदा नित्यमनुसत्ता तदा रोगाः न सम्भवति। वन्दामेव वयं सर्वे आयुर्वेदं सनातनं, यः सम्यक् जीवनोद्योग ददाति मानवाय चिरम्। आदरणीय गुरु, अन्य अतिथि, प्रिय विद्यार्थी मित्र, आयुर्वेद भारतीय परंपरा अमूल्यं रत्न अस्ति। एष न केवल रोग निवारण करोति अपितु स्वस्थ रक्षणं जीवनशास्त्रस्य मार्गदर्शनम् अस्ति। यदा आयुर्वेद स्मृति विना पक्ष्यन्ते तदा मानव जीवन प्रकृति संतुलनात् विपथ गच्छति। अन्त अस्माकं कर्तव्य आयुर्वेद संज्ञान अभ्यासस्य सुरक्षित संवर्धयितुं च। वैदिक ग्रंथं चरक संहिता सुश्रुत संहिता च एतेषु प्राचीन्यां निहितम्। अद्य आधुनिक वैज्ञानिका अपि आयुर्वेदस्य महत्त्वं स्वीकरोति। आयुर्वेदस्य प्रचार केवल औषध विज्ञानस्य न अपितु स्वास्थ्यजीवनस्य संतुलित मनस दीर्घायुष्यस्य संवर्धनं करोति। वयं सर्व प्रयत्न कुर्मः यथा आयुर्वेद विश्वे सदा जीवन उपयोगी चिरस्थायी च भूयात्। धन्यवाद। आदरणीय मुख्य अतिथे, कृपया अस्मिन् आयुर्वेद समिटे स्वयं मनोगतं प्रकाशयतु। आयोजका, मान्य गुरुजनाः, प्रिय विद्यार्थिजनाः च, अस्मिन् आयुर्वेद समिटे उपस्थित्वा मम मनः अत्यन्तं प्रसन्नं भवति। आयुर्वेद अस्माकं देशस्य गौरवः, विश्वस्य च कल्याणमार्गः अस्ति। अद्य यदा अहं विद्यार्थिनां प्रसृति विचाराणाम् उत्साहं च अपश्यं तदा मम दृढा श्रद्धा अभवत् यत् आयुर्वेदस्य भविष्यं सुरक्षितम् अस्ति। आदरणीय मुख्य अतिथया, मान्य गुरुजना, प्रियः विद्यार्थिमित्राः, अस्मिन् आयुर्वेद वर्ल्ड समिटे सहभागित्वाय सर्वेभ्यः अहं हार्दिकं धन्यवादं ज्ञापयामि। मुख्य अतिथये भवतः प्रेरकवक्ता भाषणेन अस्मान् अतिविशेष्य प्रारब्धं। गुरुः विद्यार्थिनः आयोजकाः च यथाशक्ति सहयोगं कुर्वन्तः अस्माकं समारोहं सफलं कुरुतवन्तः। आयुर्वेदस्य प्रचारसंरक्षणम् एव अभ्यासः यथासम्भवं यथा अस्माकं प्रयत्नेन साध्यते इति वयं मन्यामहे। एतेन सर्वेभ्यः स्वास्थ्य ज्ञान एव जीवनसौख्यं सम्प्रदास्यामः। अन्ते सर्वेभ्यः पुनः हार्दिकं धन्यवादः। ओम सर्वे भवन्तु सुखिनः, ओम सर्वे सन्तु निरामया। थैंक यू। भवता आमन्त्रणाय एवं हृदयपूर्वकं कृतज्ञताः स्मः।